नमस्सर्वेभ्यः। अद्य दशगणीप्रक्रियायां 20 पाठः। अद्य वयं लिट्लकारे केषाञ्चन धातूनां रूपाणि ज्ञातुं प्रयत्नं कुर्मः। प्रक्रियादृष्ट्या तत्र लिट्लकारे धातूनां त्रयः वर्गाः भवन्ति। तत्र प्रथमवर्गस्य धातूनां रूपाणि अद्य पश्यामः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। गतवर्गे लिट्लकारस्य विषये केचन अंशाः अस्माभिः ज्ञाताः। तेषां पुनरावर्तनं कृत्वा अग्रे सरामः। लिट्लकारविधायकं सूत्रमस्ति परोक्षे लिट् इति। परोक्ष अनद्यतन भूतकालवृत्तेः धातोः लिट् इति लकारः भवति। स च लिट्लकारः लिच् इति सूत्रेण आर्धधातुकसंज्ञकः भवति। लिट्लकारे प्रधानं कार्यमस्ति द्वित्वं। सर्वेषां धातूनां लिट्लकारे परे लिटिधातोरनभ्यासस्य इति सूत्रेण द्वित्वं भवति। एकाचो द्वे प्रथमस्य अजादेर्द्वितीयस्य। एकाच् धातुः चेत् प्रथमस्य एकाचः द्वित्वं भवति। अनेकाच् धातुः अजादिः चेत् द्वितीयस्य एकाचः, हलादिः चेत् प्रथमस्य एकाचः इति द्वित्वे व्यवस्था। सर्वेभ्यः धातुभ्यः न केवलम् औपदेशिकाः, आतिदेशिकाः सन्नन्ताः, यङन्ताः, यङ्लुङन्ताः सर्वेभ्यः लिट्लकारस्य योजनं भवति। द्वित्वे कृते अभ्यासकार्याणि भवन्ति। अभ्यासस्य पूर्वोऽभ्यासः इत्यनेन द्वित्वे कृते पूर्वः अभ्याससंज्ञकः भवति। तस्य कार्याणि ह्रस्वः इत्यनेन अभ्यासस्वरस्य ह्रस्वः भवति। हलादिशेषः इत्यनेन अभ्यासस्य आदिः हल् शिष्यते, अन्ये हलः लुप्यन्ते। कुहोश्चुः अभ्यासे कवर्गः अस्ति चेत् तस्य चवर्गादेशः। हकारः अस्ति चेत् तस्यापि चवर्ग चतुर्थः झकारः आदेशः भवति। अभ्यासे चर्च महाप्राणस्य अल्पप्राणः आदेशः भवति। भवतेरः भूधातोः विशिष्य अभ्यासे उकारः यः अस्ति तस्य लिटिपरे अकारादेशः विधीयते। अत आदेः अभ्यासस्य आदौ अकारः अस्ति चेत् अत आदेः इत्यनेन तस्य दीर्घः भवति। इत्येतानि अभ्यासकार्याणि भवन्ति। लिट्लकारे प्रत्ययस्य आदेशाः सन्ति। परस्मैपदे सर्वेषां प्रत्ययानाम् आदेशाः भवन्ति। परस्मैपदानां नलतुसु स्थलथुस णल्वमाः। नल् अतुस् उस् थल् अथुस् अ णल् व म इत्येते आदेशाः। नव प्रत्ययानां नव आदेशाः सन्ति। आत्मनेपदे द्वयोरेव आदेशः भवति। त झ एतयोः एष् इरेच् इति आदेशः भवति। एवञ्च इमे लिट्लकारस्य प्रत्ययाः। अ अतुः उः तत्र यत्र यत्र सकारः अस्ति ऋत्वं विसर्गः भवति। अ अतुः उः थ अथुः अ व म इति परस्मैपदे। ए आते इरे से आते द्वे ए वहे महे इति आत्मनेपदे। सर्वेषु लिट्लकारेषु एते प्रत्ययाः श्रूयन्ते एव। So everywhere we hear this. So all dhatus we have litlakara, you will be able to identify these types. So the one easy thing in litlakara is sarvatra ete eva pratyayah bhavanti. Pratyayasya parivartanam bahu nyunam. So anywhere wherever you have, this will remain. Okay. ततः लिट्लकारे बहु मुख्यः अंशः इडागमनिर्णयः। गतवर्गे अपि दर्शितं तत्र कश्चित् किञ्चित् परिवर्तनं कृतं। वलादिप्रत्ययानाम् एव इडागमनिर्णयः। आर्धधातुकस्य इड्वलादेः इत्यनेन वलादेः आर्धधातुकस्यैव इडागमः प्रसक्तः। तत्र एव सन्देहः।
यदि प्रत्ययः वलादिः नास्ति तर्हि इडागमस्य विषये चिन्तनीयमेव नास्ति। वलादिप्रत्ययानाम् इडागमः भवति वा न वा इति प्रश्नः। सामान्यव्यवस्था का अस्ति? धातुः सेट् अस्ति चेत् भवति वेट्। स्वरति सूति सूयति धूञ् उदितः वा इट् भवति। एकाच उपदेशे अनुदात्तात्। उपदेशे एकाच अनुदात्तश्च धातुः अस्ति चेत् इडागमः न भवति इति इडागमस्य विकल्पः निषेधो वा उच्यते सामान्यतः, किन्तु लिट् लकारे विशिष्य व्यवस्था अस्ति। right? So धातुः सेट् अथवा वेट् भवति चेत् लिटि सर्वेषां वलादिप्रत्ययानाम् इडागमः भवति। सर्वेषु वलादिप्रत्ययेषु सेट् इत्युक्ते सर्वेषामपि वलादिप्रत्ययानाम् इडागमः भवति। किमर्थमेवं? केन सूत्रेण इति चेत् क्रादिनियमः। कृसृ भृवृ स्तुद्रु सृश्रुवो लिटि इति सूत्रेण किमुच्यते? लिट्लकारे प्रत्ययनिमित्तः प्रकृतिनिमित्तो वा यावान् निषेधः सः एतेषाम् एव धातूनां भवति इति उक्तत्वात् अन्येषां धातूनां विकल्पेनापि निषेधः नास्ति इत्यतः सेट् धातूनां भवति, सन्देहः नास्ति। वेट् धातूनाम् अपि लिट्लकारे सर्वेषां वलादिप्रत्ययानाम् इडागमः भवति। अतः आदौ तद् द्रष्टव्यं। सेट् अथवा वेट् अस्ति चेत् लिट्लकार दृष्ट्या सः सेट् एव। यदि धातुः मूलतः अनिट् अस्ति तर्हि अग्रे किं द्रष्टव्यम्? एतेषु अष्टसु धातुषु अन्तर्भवति वा? कृ सृ भृ वृ स्तुद्रु सृश्रुवो लिटि इति द्रष्टव्यम्। एतेषाम् अष्टानां लिटि कस्यापि प्रत्ययस्य इडागमः न भवति। किमर्थम्? एते धातवः अनिटः। कृ सृ भृ वृ स्तुद्रु सृश्रुवो लिटि इत्यनेन इडागम निषेधः पुनः एतेषां धातूनामेव इति नियम्यते। अतः एतेषाम् इडागमः न भवति कस्यापि प्रत्ययस्य। तद्विना अग्रे गच्छामः चेत् यदि धातुः ऋकारान्तः अस्ति तत्र थल् प्रत्ययस्य इडागमः न भवति, अन्येषां प्रत्ययानाम् इडागमः, अन्येषां वलादिप्रत्ययानाम् इडागमः भवति। कथं ज्ञायते इदम् इति चेत् अजस्तास्वत्थल्यनिटो नित्यम् इति सूत्रेण अजन्तस्य धातोः थलि इडागमप्रतिषेधः उच्यते। ऋतो भारद्वाजस्य इत्यनेन भारद्वाजस्य मते अपि ऋदन्तानाम् इडागमनिषेधः। सो तत्र पक्षद्वयं, पक्षद्वये अपि इडागमनिषेधः थलः भवति। अन्येषां वलादिप्रत्ययानां तु क्रादिनियमात् इडागमः भवति। ऋदन्तं विहाय अन्यः अजन्तधातुः अस्ति चेत् अथवा ह्रस्व अकारयुक्तः हलन्तः, तत्र प्रायः केषाञ्चित् सन्देहः स्यात् ह्रस्व अकारः अन्ते भवेद्वा। So is this atvatah an apavada to akaranta dhatus iti prashnah syat? Na. Ajanta is one separate category. All ajantas except rikarantas are in this category. The second category of hrasva akara yukta is applicable if it is not ajanta, which is halanta. Halantaha dhatuhu api ह्रस्व अकारयुक्तः अस्ति चेत् किं भवति? थलः विकल्पेन इडागमः भवति, अन्येषां वलादिप्रत्ययानां नित्यम् इडागमः भवति। किमर्थमेवं? ऋतो भारद्वाजस्य इति सूत्रेण भारद्वाजस्य मते ऋदन्तेभ्यः धातुभ्यः एव इडागमनिषेधः। अतः अन्ये धातवः अजन्ता वा हलन्ता वा सन्ति चेत् इडागमनिषेधः नास्ति। भारद्वाजस्य मते इडागमः भवति, किन्तु अन्येषां मते अचस्तास्वत्थल्यनिटो नित्यम् इति सूत्रेण अजादिभ्यः धातुभ्यः परस्य थलः इडागमः निषिध्यते। उपदेशे अत्वतः इत्यनेन ह्रस्व अकारयुक्तानां धातूनाम् इडागमः निषिध्यते। एवञ्च थलः विकल्पेन इडागमः भवति, अन्येषां वलादिप्रत्ययानाम् इडागमः भवति। एतत् किमपि नास्ति चेत् सः अनिट् धातुः।
क्रादिषु नास्ति, ऋदन्तोऽपि नास्ति, अजन्तः नास्ति, ह्रस्व अकारयुक्तः नास्ति चेत् क्रादिनियमात् सोऽपि धातुः सेट् भवति, सर्वेषां वलादिप्रत्ययानाम् इडागमः भवति। ओके, एवम् इडागमस्य निर्णयः कर्तुं शक्यते। तत्र गृहकार्ये ये धातवः दत्ताः तत्र टु याचृ याच् धातुः सः सेट्, मूलतः एव सेट् उभयपदी, अतः तस्य सर्वेषां वलादिप्रत्ययानाम् इडागमः भवति। ययाच, ययाचतुः, ययाचुः, ययाचिथ, ययाचथुः, ययाच, ययाच, ययाचिव, ययाचिम इति सर्वत्र इडागमः भवति। श्रु श्रवणे धातुः, भृन्य भरणे धातुः, एतद् धातुद्वयं क्रादिषु अस्ति। कृ सृ भृ वृ स्तु द्रु सृ श्रु एतेषु अस्ति चेत् कुत्रापि इडागमः न भवति। शुश्राव, शुश्रुवतुः, शुश्रुवुः, शुश्रोथ, शुश्रुवतुः, शुश्रुव, शुश्राव, शुश्रुविव, शुश्रुवोलिति, शुश्रुव, शुश्रुम इत्येव रूपम्। शुश्रुम तत्र भगवद्गीतायामपि अस्ति किल, अहोबत महत्पापं कर्तुं व्यवसिता वयम् इत्यत्र शुश्रुम इति प्रयोगः अस्ति, अतः तत्र इडागमः न भवति। एवं भृ धातोः अपि बभार इत्यस्य बभृथ इति थलि बभृव बभृम इडागमः कुत्रापि न भवति। अन्यः धृञ् धारणे धातुः कृसृ भृवृ इत्यत्र नास्ति, किन्तु ऋदन्तः, अतः थलः इडागमः न भवति। दधर्थ इत्येव रूपम्, अन्यत्र इडागमः भवति। दध्रिव, दध्रिम, दध्र इव इत्यत्र यणादेशे कृते दध्रिव, दध्रिम इत्यत्र इडागमः भवति। शुञ् अभिशवे सु धातुः, डुदायिदाने दा धातुः, एतद् धातुद्वयम् अजन्त धातुः, अजन्तत्वात् थलि विकल्पेन इडागमः भवति। सुषोथ, सुषविथ इति रूपद्वयम्, एवं ददिथ, ददाथ इति रूपद्वयम्। अन्यत्र सर्वत्र इडागमः भवति। ददिव, ददिम, एवं सुषुविव, सुषुविम इति इडागमः भवति। डुपचष् पाके इति धातुः हलन्तः पच्, किन्तु ह्रस्व अकारयुक्तः, अतः तस्यापि थलः विकल्पेन इडागमः भवति। पपचिथ, पपक्थ इति रूपद्वयम्, अन्यत्र इडागमः नित्यं भवति। पपचिव, पपचिम इति। अन्ये धातवः गुः संवरणे, द्विष अप्रीतौ, रुधिर् आवरणे, हलन्त धातवः गुः, द्विष, रुध् इति, तत्र ह्रस्व अकारः अपि नास्ति, अतः एतेभ्यः परेषां सर्वेषां वलादिप्रत्ययानाम् इडागमः भवति इति निर्णयः। केऽपि प्रश्नाः सन्ति वा? भगिनी, गुः इत्यत्र फस्ट् आप्शन् न भवति वा? वादिगणः उभयपदी सकर्मकः वेट् इति अस्ति। वेट्, सत्यम्, आम्, रैट्। So guhu iti I had the same note, ma'am. That is why I gave it. I forgot. Correct. So guhu samvarane api vet dhatu. Swarati, suti, suyati, dhuny, uditah. Udit dhatuhu ataha vet asti ataha idagamaha bhavati. So idagamaha bhavati iti samanam, kintu kena karanena iti satyam. अन्ये केऽपि प्रश्नाः? Namaste, Bhagini. How about da dhatuh? Da dhatuh ajantah anitteva. Okay, thank you. It is an anit dhatu, so it will come here. Okay, okay. Anit and ajanta. Okay. Thank you. Spashtam. See,
लिट्लकारे एतदंशद्वयमेव सम्यक् ज्ञातव्यं। द्वित्वं कथं भवति, अनन्तरम् इडागमः कथम् इति। अन्यत् सर्वं इट् विल् फाल् इन् टु प्लेस्, बिकास् प्रत्ययाः समानरीत्या भवन्ति सर्वेभ्यः धातुभ्यः। कदाचित् विशेषः अङ्गकार्यमेव, अङ्गकार्यं प्रायेण ज्ञातपूर्वमेव. So it is mostly what we have studied earlier. There are only a few additions. एतत् द्वयं सम्यक् ज्ञायते चेत् लिट्लकारस्य प्रक्रिया निरोढुं शक्यते। यद्यपि दीर्घा प्रक्रिया एव भवति, तथापि निर्वाहः कर्तुं शक्यः। अग्रे गच्छामः। इदानीम् अहं प्रक्रियादृष्ट्या धातूनां वर्गत्रयं करोमि। एतत्तु केवलं प्रक्रियादृष्ट्या एव। So among the dhatus we have studied, there are 3 classes. किमर्थम् एषः वर्गः इति अन्ते पुनः पश्यामः चेत् ज्ञायते। प्रथमवर्गे प्रायेण बहवः धातवः सन्ति। तन् सन् इति धातुद्वयम् अत्र द्वितीयवर्गे अस्ति। तृतीयवर्गे एध् हु भी चुर् चिन्त् एते 5 धातवः सन्ति। तत्र ततान तेन तुः तेनुः यत्र रूपं पश्यामः चेत् स्पष्टं ज्ञायते किमर्थम् एवम् इति। तत्र तन् सन् ससान सेनतुः सेनुः इत्यादि भवति। तत्र एत्वं भवति अभ्यासस्य। सो तादृशाः धातवः द्वितीयवर्गे सन्ति। तृतीयवर्गे एधामास, जुहवामास, बिभयामास, चोरयामास, चिन्तयामास, आम् अनन्तरं कृभ्वस्तीनाम् अनुप्रयोगः इति भवति। सः द्वितीयः तृतीयः वर्गः। अन्ये सामान्यधातवः प्रथमवर्गे सन्ति। आदौ प्रथमवर्गे किं भवति इति ज्ञात्वा अनन्तरं द्वितीयवर्गस्य तृतीयवर्गस्य च प्रक्रियां पश्यामः। तत्र आदौ लिट्लकारे द्वित्वं कर्तव्यं। ततः पूर्वं केषाञ्चन धातूनां विशेषाः ज्ञातव्याः। इदानीम् एते धातवः सन्ति। भू अद् हन् दिव् सिव् सु सि तुदु नुद् रुध् भिध् क्री प्रि एते धातवः। तत्र भूधातोः एकः विशेषः ज्ञातः पूर्वमेव। भवतेरः इत्यनेन अभ्यासस्य अकारादेशः भवति। अपरः एकः विशेषः अस्ति। भुवो वुक् लुङ् लिटोः इति सूत्रमस्ति। भुवः वुक् आगमः स्यात् लुङ् लिटोः अचि इति सूत्रार्थः। लुङ्लकारस्य लिट्लकारस्य च अचि परे अजादिप्रत्ययः अस्ति चेत् भूधातोः वुक् इति आगमः भवति। वुक् इति कित् आगमः, उकारः उच्चारणार्थः, वकारागमः इति अर्थः। अजादौ प्रत्यये परे वुक् इति आगमः भवति। Now if we just go back and look at the pratyayas of litlakara, so bhudhatuhu set asti. Set asti ityatah atra itha iva ima thal va ma ityetesham trayanam api idagamah bhavati. आत्मनेपदं नास्ति, भूधातुः परस्मैपदी। सो अ अतुः उः, इथ अथुः अ इव इम इति प्रत्ययाः। सर्वे प्रत्ययाः अजादि प्रत्ययाः। परस्मैपदे धातुः सेट् अस्ति चेत् सर्वे प्रत्ययाः अजादि प्रत्ययाः। इदानीम् अत्र किमुच्यते अनेन सूत्रेण, भुवः वुगागमः स्यात् लुङ् लिटोः अचि इत्युच्यते। अनन्तरम् एकं वाक्यमस्ति सिद्धान्तकौमुद्यां, नित्यत्वात् वुक् गुणवृद्धि बाधते। अयं वुगागमः नित्यः, नित्यत्वात् गुणं वृद्धिं च बाधित्वा वुगागमः भवति इति अनेन उच्यते। नित्यं नाम किम् इत्युक्ते कः अर्थः, इदानीम् अग्रे एव पश्यामः। तत्र पित्सु प्रत्ययेषु लिट्लकारे गुणस्य वृद्धेः च प्रसङ्गः अस्ति। तत्र नल् इति आदेशः यत्र भवति सः णित् प्रत्ययः अस्ति। णित्वात् तत्र वृद्धिः भवति।
अन्यत्र थल् प्रत्यये गुणः भवति। अत्र किमुच्यते नित्यत्वात् वुक् गुणवृद्धि बाधते। इदं नित्यम् इत्युच्यते। नित्यं नाम किं ज्ञातं स्यात् प्रायः। कृताकृतप्रसङ्गी शास्त्रं नित्यम् इति अस्माभिः उच्यते। कृत अकृत प्रसङ्गी शास्त्रम् नाम इदानीं भू अ नल् प्रत्ययः अस्ति, तत्र अचोर्णिति इत्यनेन वृद्धिः करणीया वा भुवो लुङ्लिटोः इत्यनेन वुगागमः करणीयः वा इति प्रश्नः। वस्तुतः अस्माभिः सामान्यतः कथं निर्णयः क्रियते? विप्रतिषेधे परङ्कार्यम् इत्युच्यते। तर्हि परसूत्रमस्ति अचोर्णिति। गुणं स्वीकुर्मः चेदपि सार्वधातुक अर्धधातुकयोः इति गुणः सप्तमाध्यायस्य तृतीयपादे अस्ति। अतः गुणो वा वृद्धिर्वा परतः एव भवति। तथापि अत्र विप्रतिषेधे अपि अस्माभिः वुगागमः एव क्रियते। तत्र किं कारणं? नित्यं। नित्यं नाम किं? कृत अकृत प्रसङ्गी. If we have two sutras A and B, let us assume A can apply both before B and after B. That is, whether you apply B or not, you can still apply A. So the nimitta for A is not affected by doing B. But if you do A first, you cannot apply B because the nimitta for B is destroyed by A. So A can apply both before and after B, but B cannot apply after A. It can only apply before A, it cannot apply after A. So in such case, A is called nitya. Krita akrita prasangi. Anyasmin सूत्रे अथवा तत्कार्ये कृते अकृते वा यत् कार्यं प्रवर्तते तन्नित्यम् इत्युच्यते। उदाहरणम् अत्र अचोर्णिति इति वृद्धिः, भुवो वुग् लुङ्लिटोः इति वुक्। वुक् आगमस्य किं निमित्तं? भूधातुः अजादिप्रत्ययः, लुङ्लकारस्य लिट्लकारस्य वा अजादिप्रत्ययः। वयम् आदौ वृद्धिं कुर्मः चेत् भौ अ तदनन्तरमपि उगागमः भवति। किमर्थं? तत्र भूधातुः अस्त्येव, अजादिप्रत्ययः अस्त्येव। अतः वृद्धिः क्रियते चेदपि वुक् भवति, वृद्धिः न क्रियते चेदपि वुक् भवति। किन्तु उगागमम् आदौ कुर्मः चेत् किं भवति? भूव अ। तत्र अचोर्णिति कदा भवति? अजन्तस्य धातोः वृद्धिः। धातुः अजन्तः अस्ति चेत् वृद्धिः, वुगागमः क्रियते चेत् अजन्तत्वं नास्ति, वृद्धिः न भवति। So vuk can apply before vriddhi or after vriddhi, whereas vriddhi cannot apply after vuk. In such case, vugagama is called nitya. Krita akrita prasangi shastram nityam. Ataha vuk nityaha परात् नित्यं बलवत् इति परिभाषा अस्ति। परसूत्रापेक्षया अपि नित्यशास्त्रस्य बलवत्वम्। अतः अत्र नित्यत्वात् वुक् गुणवृद्धि बाधते इति सिद्धान्तकौमुद्यां दीयते। सो irrespective of anything else, directly भूधातोः वुगागमः क्रियते सर्वेषु प्रत्ययेषु. So first we do the vuk. वुक् इति कित् आगमः अस्ति, अतः आद्यन्तौ टकितौ इत्यनेन अन्तावयवः भवति. So we add it to the end of bhu. So bhuv a. Vugagame krite dvitvam kriyate. Okay. So because it is nitya, we apply vuk first and then proceed with the other karyas. Iti bhudhatoh visheshah. केपि प्रश्नाः? नमस्ते भगिनी।
Bhuvagamaha is applicable to other lakaras also, or only? Lung and lit. We haven't come across lung yet, so that is why we are seeing this sutra here. Only lit and the next one lung. Abhut, abhutam, abhuvan, abhu an. Tatra ugagamah bhavati. Okay. Thank you. अग्रे गच्छामः. अद् धातोः कश्चित् विशेषः अस्ति. तत्र आदेशः अस्ति. लिटि अन्यतरस्याम् इति सूत्रम्. लुङ्सनोः घस्ल इत्यतः घस्ल इति अनुवर्तते. अद् धातोः अन्यतरस्याम् विकल्पेन घस्लादेशः भवति लिट् लकारे. So the ad dhatu is optionally replaced by ghasl. This is actually in the ardha dhatuke ityadhikaraha. So lit lakare vivakshite eva ad dhatoh ghasl iti adeshah bhavati. Anekaltvat sarvadeshah. So ad is fully replaced by ghasl. So it becomes ghas lit. Likaraha itsamyakah. Upadeshe ajanunasika ityanena itsamyakah. So you get ghas lit. This is optional. So ad lit ityapi rupani bhavanti, ghas lit ityapi rupani bhavanti. Sarvani rupani. All 9 forms have 2 things, one with ad and one with ghas. So ada adatuhu aduhu iti adesha abhava pakshe rupani. Jaghasa jakshatuhu jakshuhu iti adesha pakshe rupani. So we will get 2 forms for ad dhatu because of ghas. Okay. So for the purpose of prakriya, we will just take ghas separately. Sarvam karaniyam tatra dvitvam karaniyam yadyat karyam karaniyam sarvam api karaniyam ataha ghas iti prithageva svikurmah. Antimam asti han dhatoh kaschid visheshah tatra kutvam vidhiyate. Abhyasach iti sutram asti. Asmabhihi ekam sutram adhitam. Ho hanter ninneshu. Hantehe hakarasya niti niti nakare pare kutvam bhavati iti sutram. Tasya agrimam sutram asti abhyasach. Abhyasat parasya han dhatoho hakarasya kutvam bhavati. Irrespective of what comes later. Tatra ho hanter ninneshu ityatra paranimittani santi. Agre nyit pratyayah nit pratyayah nakaro va apekshate. Atra kimapi napekshate. Abhyasah asti chet. Arthat vayam yada dvitvam kurmah samanantaram abhyasat parasya dhatoho abhyasasya na. Remember, this is abhyasat parasya dhatoho. Abhyasa is the first part. For the second part, we are doing kutva. So han dhatuh asti. Liti dhator anabhyasasya ityanena dvitvam bhavati. So we get han, han. Haladisheshaha ityanena nakarasya lopaha. So we get ha, han. Abhyasasya hakarasya kim bhavati? Kuhoshchuhu. Abhyase hakarah asti chet tasya chutvam bhavati. Jhakarah. So you get jha, han. Abhyasat parasya hakarasya abhyasach iti sutrena kutvam bhavati. Jha, ghan. Jhakarasya abhyase charcha ityanena jashtve krite jaghan iti rupam. So jaghana, jaghnatuhu, jaghnuhu iti rupani. Prathama hakarasya kuhoshchuhu ityanena chutvam bhavati. Dvitiya hakarasya abhyasach iti sutrena kutvam bhavati. So chavargasya chaturthaksharam, kavargasya chaturthaksharam. Jaghan iti bhavati. So etani sutrani drishtva adau prathama vargasya dhatunam dvitvam kurmah. So we will first do the first step in lit lakara is always dvitva. So bhuv, bhu dhatuh asti tasya vugagamah kritah. Bhuvo vuglung litoho nitya karyam ityatah adau vugagamah kriyate. So bhuv liti dhator anabhyasasya iti dvitve bhuv bhuv haladisheshah vakarasya lopaha.
सो भू भूव ह्रस्वः ऊकारस्य उकारः सो भू भूव भवतेरः इत्यनेन उकारस्य अकारादेशः सो भ भूव तस्य अभ्यासे चर्च इत्यनेन भकारस्य बकारे कृते बभूव इति रूपं भवति. Right? So this is the anga. बभूव इति अङ्गम् अ अतुः उः इत्यादि प्रत्ययाः. द्वितीयमस्ति अद् धातुः आदेशः नास्ति इति मत्वा सो अद् अद् लिटि धातोरनभ्यासस्य इति द्वित्वम् अ अद् हलादिशेषः इत्यनेन दकारस्य लोपः अत आदेः इत्यनेन आदेः अकारस्य दीर्घः सो आ अद् अकस्सवर्णे दीर्घः सो आद् आद् इति अङ्गम् अ अतुः उः आद आदतुः आदुः इति रूपाणि भवन्ति. अपरमस्ति घस् लिट्यन्यतरस्याम् इति घस्लादेशः. सो वी हाव् घस् तस्य द्वित्वे घस् घस् हलादिशेषः घ घस् घकारस्य कुहोश्चुः इत्यनेन चुत्वे झ घस् झकारस्य अभ्यासे चर्च इत्यनेन चर्त्वे जघस् इति अङ्गं भवति. जघास जक्षतुः जक्षुः इति रूपम्. हन् धातुः सो दृष्टमस्माभिः हन् हन् लिटि धातोरनभ्यासस्य इति द्वित्वम् हलादिशेषः ह हन् कुहोश्चुः झ हन् अभ्यासाच्च इति हकारस्य कुत्वम् झ घन् अभ्यासे चर्च इति झकारस्य जकारः जघन् जघन् इति अङ्गम् जघान जघ्नतुः जघ्नुः इति रूपम्. दिव् धातुः बहु सरलम् लिटि धातोरनभ्यासस्य इति द्वित्वे दिव् दिव् हलादिशेषः इति वकारस्य लोपे दिदिव् समानरीत्या सिसिव् सो सिव् becomes सिसिव्. सो एतानि अङ्गानि. सु धातुः सु सु किमपि नास्ति अत्र केवलं द्वित्वम् एव क्रियते. सु सु इति अङ्गम् सि अस्ति चेत् सि सि. तुद् धातुः तुद् तुद् हलादिशेषः तु तुद्. So all these are very easy. Nud becomes nu nud. Rudh becomes rurudh. Bhid bibhid. So atra bhibhid abhyase charcha iti adehe bhakarasya bakarah. So bibhid. Kri. So kri kri haladisheshah iti rephasya lopah. So ki kri hrasvah ki क्री अभ्यासे चर्च क्षम्यतां कुहोश्चुः इत्यनेन ककारस्य चकारः सो चिक्री इति अङ्गम्. प्री इत्यत्र तु प्री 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 हलादिशेषः पी प्री ह्रस्वः पिप्री इति अङ्गम्. एते एव प्रथमवर्गस्य धातवः. आदौ द्वित्वे कृते अङ्गं किं भवति इति ज्ञातम्. एतेषाम् इडागमनिर्णयः कथम्? इडागमनिर्णये किं ज्ञातव्यम्? अनिट् धातवः चेदेव क्लेशः. यस् प्रिया भगिनी. In ad dhatuhu, how does that dakara lopaha happens? Haladi seshaha. Ad becomes a ad by haladi seshaha. So halamadihi ityeva. The first hal gets deleted. The first hal of the abhyasa. Oh. It is not that the hal has to be at the beginning of the abhyasa. अभ्यासस्य आदिः हल् इत्यत्र प्रथमः हल् शिष्यते अन्ये हलः लुप्यन्ते इत्येव अर्थः. Here the pratamaha hal lupyate, it happens, right? Oh, sorry. I mean, what am I saying? I'm saying the reverse. अभ्यासस्य आदिः हल् शिष्यते अन्ये हलः लुप्यन्ते. अभ्यासस्य आदौ हल् अस्ति चेत् सः शिष्यते अन्ये हलः लुप्यन्ते. I told completely the reverse. In ad that आदौ अत्र हल् नास्ति.
आदौ हल् अस्ति चेत् सः शिष्यते, यथा भू इत्यत्र आदौ भकारः अस्ति सः शिष्यते, अन्ये हलः सर्वेपि लुप्यन्ते. Oh, I thought the first hull of the No, abhyas. I told completely reverse. I'm sorry. Okay. Not the first hull. At the beginning of the abhyasa, whatever hull is there remains. The other hulls get deleted. Okay. अतएव तत्र आदि शब्दः प्रयुक्तः अस्ति. Here there is no hull adi, so the second one goes off. Right. Okay. So everything else gets deleted. Okay. Thank you. Yeah. So इडागमस्य विषये किं चिन्तनीयम्? अनिट् धातूनां विषये एव चिन्ता करणीया. यतोहि जानीमः सेट् अस्ति चेत् क्लेशः एव नास्ति, सर्वेषां प्रत्ययानाम् इडागमः भवति. अनिट् धातुः अस्ति चेत् अस्माकं क्रमम् आश्रित्य तत्र निर्णयः कर्तव्यः. तत्र अनिट् धातुषु प्रथमः अस्ति अद् धातुः. तत्र विशिष्टं सूत्रम् अस्ति. So ad actually it should belong to the upadeshe atvatah, right? It is a halanta dhatu with a hrasva akara. So going by the flow chart, it should get weight, thali weight anyatra set iti bhavet. But there is a very special sutra, id atyarthi vyayatinam. So this is a sutra which re-emphasizes idagama for these three dhatus. एतेभ्यः परस्य थलः इडागमः भवति, नित्यं भवति इति अनेन सूत्रेण उच्यते. अत्ति अर्ति व्ययतीनाम्. सो अत्ति अर्ति व्ययति इत्येतेषां थलि इडागमः भवति. So they get idagama compulsorily for thal. So instead of weight, they are getting set. They are becoming set. That is the adhatuhu set bhavati. Sarvesham valadi pratyayanam idagamaha bhavati. It is an exception to the flow because of the sutra idatyarthi vyayatinam. Okay. Then you have the adesha for adhatu, ghas dhatu. Tasya vishaye kim bhavati इति चेत् सूत्रे किमस्ति? अचः तास्वत् थलि अनिटः इत्युच्यते. So taswat, the sutra is giving what happens in tas tadeva atrapi bhavati iti. Tatra achastasvat thalyanito nityam iti sutram pashyamah chet tatra vyakhyane uchyate. If there is a case where the dhatu is not present in thas at all, यथा घस धातुः लुट्लकारे नास्त्येव, यतः आदेशः कदा भवति? लिट्लकारे आदेशः अस्ति, लुङ्लकारे आदेशः अस्ति. लुट्लकारे अधधातोः घस्ल आदेशः नास्त्येव. अतः तत्र अचस्तास्वत्थल्यनिटो नित्यम् अथवा उपदेशे अत्वतः इति सूत्रयोः प्रसक्तिरेव नास्ति. अतः तत्रापि इडागम प्रतिषेधः न भवति. प्रतिषेधः न भवति इत्युक्ते सः अपि सेट् एव भवति. So both ad and ghas, they are set in litlakara. That is litlakare sarvesham valadi pratyayanam idagamah bhavati. Now going to the remaining. So we have han, su, si, tud, nud, rudh, bhed, kri, pri. Etesham vishaye kim bhavati iti drashtavyam. Set dhatavah tu bhu, div, siv, kleshah nastyeva. So if we put these in our flow chart. Now bhu, div, siv, ete set dhatavah. Right? Ataha sarvesham pratyayanam idagamah bhavati. अदधातोः इडत्यर्थि व्ययतीनाम् इति विशेष विधानात् सर्वत्र इडागमः भवति. घस धातोः तासि अभावात्, because it is not in thas, kradi niyamat idagamah bhavati. So all these dhatus will get set everywhere. Coming to the remaining, han dhatu is halanta hrasva akara yuktah. Ataha atra bhavati. Thali weight anyatra set. Su, si, kri, pri ete
ajantaha dhatavah. So because they are ajantas, they also fall under this category. Thali idagamaha vikalpena bhavati, anyatra nityam bhavati. So tud, nud, rudh, bid, they fall directly here. They are not in any of these. Ridantaha na, ajantaha na, hrasvakaraha nasti. Ataha sarvesham pratyayanam idagamaha bhavati. So in the first category, 5 plus 4, 9 dhatus get set everywhere for all lit pratyayas, whereas for these 5, han, su, si, kri, pri, thalaha idagamaha vikalpena bhavati, anyesham valadi pratyayanam idagamaha nityam bhavati. Okay, prashnaah santi va? Bhagini, what is the difference between ityukte gata flow chart taha idanim No nutanata No valadi difference. I'm just अत्र लिटि सर्वेषु वलादि प्रत्ययेषु सेट् इति सर्वत्र लिखितम् अस्ति. Gatavarge na asit, it was just I had assumed that everybody will know that, because see idagamaha ityukte valadi pratyayanam eva arthadhatukasya valadehe. The moment we start talking about idagama, it is only for valadi pratyayas. Anyesham na bhavati na prapnotyeva. There is no question. So in the flow chart which I showed last class, I had left it because I had assumed that, I mean, when I talk about idagama, I am talking only about valadi pratyayaha. Kintu kaishchid uktam evam भ्रमः भवति अन्येषु प्रत्ययेषु इत्युक्ते सर्वेषां प्रत्ययानां इडागमः भवति वा इति प्रश्नः पृष्टः. स्पष्टप्रतिपत्त्यर्थम् अन्येषु वलादि प्रत्ययेषु इति मया अत्र लिखितम्. But this is what I meant last class also. When I said सर्वेषु वलादि प्रत्ययेषु इत्येव विवक्षा. यतोहि प्रत्ययः वलादिः नास्ति चेत् इडागमस्य प्रसक्तिरेव नास्ति. Okay, now I get it, Bhagini. I refined it. I made 2 refinements from the chart only for clarity. One is this. Valadi pratyayanam vishaye eva asmabhihi uchyamanam asti. And second here, hrasva akara yuktaha is for halanta dhatu. If it is ajanta, it need not be hrasva akara only. As in dirgha akaranta dhatus will also fall under this category. So ajanta iti prathak, halanteshu hrasva akara yuktaha iti prathak. Okay, अग्रे गच्छामः. इदानीम् एतेषां धातूनां प्रक्रियाम् एकैकशः पश्यामः. ततः आदौ अङ्गकार्याणां विषये. वस्तुतः प्रायेण सर्वाणि अङ्गकार्याणि ज्ञातपूर्वाणि एव. So they are not new as such, but किं भवति इति ज्ञातव्यम्. अचोयिणिति इति सूत्रम्. यथा गुणस्य सामान्य सूत्रद्वयं सार्वधातुक अर्धधातुकयोः पुगन्तलघूपधस्य च, एवं वृद्धिः इत्युक्ते सूत्रद्वयं सर्वत्र अस्माभिः स्मर्तव्यम्. अचोयिणिति अत उपधायाः. अचोयिणिति अजन्तस्य अङ्गस्य वृद्धिः भवति. कदा? ञिति णिति च प्रत्यये परे. प्रत्ययः ञित् अस्ति चेत् अथवा णित् अस्ति चेत्. एतावता लकारेषु अस्माभिः एतत् न दृष्टम्. We only saw णिच्. किन्तु णिचि परे अजन्तः धातुः न आसीत्. चुर् चिन्त् इति हलन्तः धातुः. अतः अचोयिणिति इति सूत्रस्य अध्ययनम् अस्माभिः अत्र दशगणी प्रक्रियायां न कृतं. बट इट्स अ वेरी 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 कॉमन सूत्र. सर्वत्र अस्य प्रसक्तिः भवति. विशिष्य कृत्सु ये ण्यत् प्रत्ययाः अथवा णित् प्रत्ययाः ण्वुल् घन्य सर्वत्र भवति. अत्रापि यत्र यत्र णित् प्रत्ययः. अत्र किमर्थम् अस्माभिः दृश्यते? नल् इति आदेशः अस्ति. परस्मैपदानां नल् अतुस् उस् स्थल् अथुस् अ नल् व म स्थलद्वये नल् अस्ति. सः णित् प्रत्ययः. णिति प्रत्यये अचोयिणिति इत्यनेन वृद्धिः भवति. यं वृद्धिः सार्वधातुक अर्धधातुकयोः इति गुणस्य अपवादः. दिस् इस् एन् अपवाद टु गुण. गुणं बाधित्वा वृद्धिः भवति. यथा चिक्री इत्यस्ति. क्री धातुः अ
नल् प्रत्ययः तत्र चिक्री इति ईकारः तस्य अकारे परे चिक्रै अचोणिति इत्यनेन वृद्धौ ईकारस्य ऐकारः ततः एचो अयवायावः इति आयादेशे चिक्राय इति रूपं भवति। द्वितीयं सूत्रमस्ति वृद्धेः अत उपधायाः। अतः ह्रस्व अकारस्य कुत्र अस्ति ह्रस्व अकारः उपधायाम् अस्ति चेत् उपधाभूतस्य ह्रस्व अकारस्य वृद्धिः भवति नीति णिति च प्रये। सो अकारस्य वृद्धिः आकारः। सो ततन् तन् धातुः सो ततन् becomes tatana. पपच becomes पपाच पपाठ सर्वत्र भवति। अकारः अस्ति चेत् तत्र अत उपधायाः इत्यनेन वृद्धिः भवति। एकं स्मर्तव्यम् इदं पुगन्तलघुपदस्य च इत्यस्य अपवादः न। किमर्थं तत्र इक् उपधायाम् अस्ति चेदेव गुणः भवति। पुगन्तलघुपदस्य च इति इ उ ऋ ल इति उपधायाम् अस्ति चेदेव गुणः। अकारः उपधायाम् अस्ति चेत् पुगन्तलघुपदस्य च इत्यस्य प्राप्तिः नास्ति। सो अत उपधायाः इज नॉट एन अपवाद टू पुगन्तलघुपदस्य च। सामान्यतः वी थिंक दैट अचोणिति इति सार्वधातुक अर्धधातुकयोः इत्यस्य अपवादः। The moment we say अत उपधायाः we tend to think that it is an अपवाद to पुगन्तलघुपदस्य च. It is not. So अकारः उपधायाम् अस्ति चेत् वृद्धिः भवति। इक् उपधायाम् अस्ति चेत् अत्रापि पुगन्तलघुपदस्य च इति प्रवर्तते। So even here you will get पुगन्तलघुपदस्य च. So दिदिव गुणः भवति दिदेव. It is not that नीति णिति प्रये वृद्धिः एव भवति इति न। अजन्तम् अस्ति चेत् वृद्धिः ह्रस्व अकारान्तम् ह्रस्व अकारः उपधायाम् अस्ति चेत् वृद्धिः इक् वर्णः लघु इक् वर्णः उपधायाम् अस्ति चेत् गुणः भवति even if it is a नीत् or नित् प्रत्यय। Okay, so अन्यदेकम् अत्र बहु विशिष्टम् अस्ति नल् उत्तमो वा इति सूत्रमस्ति। तत्र प्रथमपुरुषे एकवचने अपि नल् इति प्रत्ययः अस्ति, उत्तमपुरुषे एकवचने अपि नल् प्रत्ययः अस्ति। उभयोः भेदः अस्ति वा इति चेत् अस्ति। कः भेदः? उत्तमः नल्, उत्तमपुरुषे यः नल् प्रत्ययः सः विकल्पेन नित् भवति। वस्तुतः नल् तु नित् एव, चुटु इत्यनेन नकारस्य इत्संज्ञा भवति, किन्तु अनेन सूत्रेण विशिष्य नित्व अभावः विकल्प्यते। So it behaves optionally like nit and therefore रूपद्वयं भवति। अत्र चिक्री नित्वम् अस्ति चेत् वृद्धिः अचोणिति इति वृद्धिः भवति। चिक्रै एचो अयवायावः इति आयादेशे चिक्राय इति रूपं भवति। नित्वं नास्ति चेत् किं भवति? सार्वधातुकार्धधातुकयोः इत्यनेन गुणः भवति। So we get चिक्रे ayadeshe chikraya. So everywhere if you look at the forms, say chakara chakratuhu chakruhu, chakartha chakratuhu chakra, chakara chakara, papatha papatha, papacha papacha. Tatra uttama purushe rupadvayam bhavati. Kimartham rupadvayam? Tatra nitvam vikalpyate. So nit bhavati ched vruddhihi, nit na bhavati chet gunaha iti bhedaha. Okay. So naluttamo va iti sutrena uttama purushe yaha nal pratyayaha saha vikalpena nit bhavati. The nitva itself is being made optional here. So sarvatra tatana tatana, papacha papacha, ata upadhayaha athava achoiniti ubhayamapi vikalpyate. Tadabhave ajantam asti chet sarvadhatuka ardhadhatukayoho iti gunah bhavati. Hrasva akaraha upadhayam asti chet kimapi na bhavati. So tatana a tatana ityeva bhavati. Then
we already know the guna sutras yatra vruddhihi nasti. सार्वधातुकार्धधातुकयोः इत्यस्य अपवादत्वेन यत्र अचोयणिति इत्यस्य प्रवृत्तिः नास्ति तत्र सार्वधातुकार्धधातुकयोः इति भवति. Where the pratyaya is not nit, there you will get guna by सार्वधातुकार्धधातुकयोः. पुगन्तलघुपधस्य च इति तु णिति अपि भवति णित् भिन्ने अपि भवति. यथा चिक्रीथ खल् प्रत्ययः णित् नास्ति, अतः सार्वधातुकार्धधातुकयोः इत्यनेन गुणे चिक्रेथ इति भवति. दिदिव अत्र नल् प्रत्यये अपि पुगन्तलघुपधस्य च इत्यनेन गुणः भवति. सो दिदेव दिदिवतुः दिदिवुः, दिदेविथ दिदिवथुः दिदिव, दिदेव दिदिविव दिदिविम इति रूपाणि. सो वृद्धिः गुणः, कुत्र वृद्धिः भवति कुत्र गुणः भवति इति ज्ञातव्यम्. सो णित् प्रत्ययः नल् अस्ति चेत् अङ्गम् अजन्तम् अस्ति अथवा ह्रस्वकारः उपधायाम् अस्ति चेत् वृद्धिः भवति. अचोयणिति अत उपधायाः वृद्धेः सम्भवः यत्र नास्ति तत्र सार्वधातुकार्धधातुकयोः अथवा पुगन्तलघुपधस्य च इत्यनेन गुणः भवति. Yes. Bagini, how come we call these pratyayas pit, Bagini? Here, normally there is no such classification in the Arvadhatuka pratyayas. Next sutra is there. It is still pit, as in see. For the guna or vruddhi, you don't need pit, right? It is just sarvadhatuka or ardhadhatuka. Ardhadhatuke api gunaha vruddhihi bhavati. Huh? You don't need a pit to say that there will be guna or vruddhi. You will need that to prevent guna or vruddhi for a pit. Tadartham agrimam sutram asti. We will come to that. Okay. Okay. Yeah. Thank you. So atra apitsu guna vruddhi nishedhaha. Yadyapi litlakaraha ardhadhatukaha. Because it is ardhadhatuka, sarvadhatukam apit will not apply. But tadagrimameva sutram asti asanyogat lit kit. So spashtam. So angam asanyogantam bhavet. So asanyogat paraha lit lakarasya apit pratyayah. So pitvam to atrapi asti. Kila tip sip mip iti trayah pit pratyayah. Apit pratyayah sarvadhatukatvam napekshate. So sarvadhatukam apit applies only for sarvadhatukas. Because lit lakara is ardhadhatuka, vishishya atra sutram kritam asti asanyogat paraha lit lakarasya apit pratyayah kidvat bhavati. Ayamapi visheshaha atra kitvam vidhiyate natu ngitvam. Sarvadhatukam apit ityatra ngit iti anuvartate. गाङ्कुटादिभ्यो निन् ङित् इति प्रथमं सूत्रं पादस्य. विजयिट विभाषोर्णोः सार्वधातुकम् अपित्. अपित् सार्वधातुकं ङिद्वद् भवति इति तत्र ङित्वम् अतिदिश्यते. अत्र तु लिट्लकारस्य किद्वत् अतिदेशः अस्ति. ङित् कित् एतयोः कश्चित् भेदः अस्ति. They are mostly the same. गुणनिषेधः ङिति वा किति वा समानं भवति. Kintu kiti pare, we saw this in Yasut, right? So kida shishi ityanena kitvam vidhiyate chet samprasaranam ityadi vishishtam karyam kadachit bhavati. But for our purpose, we only need the guna nishedha. Kidvat bhavati chet niti cha ityanena guna vruddhi nishedha bhavati. So here also only in tip, sip or mip. That is null, tha or null. Tatraiva gunaha athava vruddhihi. Anyeshu pratyayeshu guna vruddhihi na bhavati. Parasmai pade. Atmane pade tu sarve api apit pratyayaha sarvatra guna vruddhi nishedhaha. Okay. So asanyoga litkit ityanena litlakarasya apit pratyayasya kidvad bhavaha atidishyate. So dideva didivatuhu didivuhu. Rurodha rurudhatuhu rurudhuhu.
आत्मनेपदे अपि रुरुधे रुरुधाते रुरुधिरे कुत्रापि गुणः न भवति आत्मनेपदे परस्मैपदे the usual tip sip mip tatra gunaha अथवा वृद्धिः अन्येषु प्रत्ययेषु न भवति ओके अत्र इतोपि कानिचन सूत्राणि सन्ति समयः अतीतः I think we will stop here because litlakara by itself is heavy. I was actually thinking we can actually go to the actual prakriyas but mastu mandameva kurmah adya etesham sutranam artham janantu. So please go back and practice the dvitvasya abhyasam kurvantu yatha atra kritam. So atra ye dhatavah adhitaah tesham kritam, but you can go back and practice both the dvitva and idagama for random dhatus. You can just pick some dhatu from the dhatu patha and try if you can guess what will be once you do the dvitva, what is the anga you get and what should be the idagama for that. That is which category it belongs to. Okay, so just pick some random dhatus and practice. So itopi kanichana sutrani santi tadrishtva agrima varge rupani pashyama. Excuse me. Asanyogat paraha. What does that actually mean? Asanyogat paraha litlakarasya. Tatra sanyogah asti chet dhatau sanyogah asti chet तत्र किद्वद् भावः न भवति यथा मन्थ इति धातुः अस्ति मन्थ धातोः लिट्लकारे ममन्थ अ इति भवति अथवा अतुः तत्र किद्वद् भावः न भवति यदि किद्वद् भावः भवति तदा अनिदितां हल उपधायाः किङिति इत्यनेन नलोप प्रसङ्गः भवति सः न इष्यते. So if the dhatu originally has a sanyoga like month dhatuhu, so if you have mamanth and atuhu, tatra kidvad atideshah na bhavati. So the aniditam hala upadhaya kingeti will not apply there. Okay. So we don't have here we have all, but we don't have a dhatu like this in this 10. Yes, we don't have that dhatu. Okay. Such a dhatu here. Okay. Thank you. अन्ये केऽपि प्रश्नाः? भगिनी मम प्रश्नः आसीत् किल भविता इत्यत्र इडागमः किमर्थं न भवति? A very good question. Actually, if you have thought, idagamस्य प्राप्तिः कथं तद्वदति वा? So for the others who don't know the background, भगिन्याः प्रश्नः आसीत् तत्र वस्तुतः तत्र परीक्षायां the assignment has a question. भविता इत्यत्र इटः गुणः कुतो न भवति? Okay. So before answering that, we should understand गुणस्य प्राप्तिः कथं. प्राप्तिः अस्ति चेत् तस्य निषेधः वक्तुं शक्यते. प्राप्तिः कथं गुणस्य? कोऽपि वक्तुं शक्नोति वा? भविता इत्यत्र रूपं कथं भवति तत् आदौ द्रष्टव्यं. लुट्लकारः बहु पूर्वम् अधीतः स्मर्यते वा? भो धातोः लुट्लकारः किं भवति? भूति किं भवति? एनिबडी? लुट प्रथमस्य डारौ रसः. सो भूतासति स्यतासि लुटोः इत्यनेन तास् विकरणः. Then bhutas. Okay, so we will see. So I tas ti tatra tas pratyayasya idagamah bhavati, right? So by ardhadhatukasya dvaladehe. So now ti pratyayasya luta prathamasya darau rasah ityanena da. Then agre kim bhavati? हरि ओम्. Huh? हरि ओम्. श्रूयते वा भगिनी? श्रूयते भगिनी. दीधिवेवीतामित्यनेन तत्तु इडागम निषेधः. प्राप्तिः कथम् इति आदौ प्रश्नः, मम प्रश्नः. तत्तु उत्तरं सत्यं. प्राप्तिः कथं? टेः इत्यनेन टिलोपः भवति. भू इ त आ. अग्रे भो इ त आ भविता इति रूपम्. अत्र गुणस्य प्राप्तिः कथं? गुणस्य निषेधः कथम् इति प्रश्नः. प्राप्तिः कथम्
इति आदौ वक्तव्यम्। उत्तरं तु बहु सरलम्, एकं सूत्रमस्ति, तेन गुणनिषेधः भवति। प्राप्तिः कथं, केन सूत्रेण अत्र गुणस्य प्राप्तिः? The question is, why is there no guna for it? My question is, how is the prapti for guna? भगिनी सार्वधातुक अर्धधातुकयोः इत्यनेन न भवति। भवति वा सार्वधातुक अर्धधातुकयोः इति? तदेव प्रश्नः, तदेव चिन्तयतु इत्येव। सार्वधातुक अर्धधातुकयोः इति भवति वा? भू इत्यस्य अस्ति, भू इत्यस्य सार्वधातुक अर्धधातुकयोः इत्यनेन गुणः कृतः। अस्य इकारस्य सार्वधातुक अर्धधातुकयोः इत्यनेन गुणः कर्तुं शक्यते वा न वा? श्रीलक्ष्मी भगिनी। तत्तु इडागमः प्रत्ययस्य अङ्गः एव भवति खलु। तर्हि I do not know how to thread it in a thing, but it is circling everywhere. I know I going to bring it in the way I can put it across. बहु सरलम् उत, तत्र विशेष्य किमपि नास्ति, but just see, it is such points which actually tell us if we have really understood what we have been applying. He is not a sarvadhatuka or ardhadhatuka pratyaya. It is just no, we are saying sarvadhatuke pare. So there is t is from tas. Tas is an ardhadhatuka pratyaya. सार्वधातुके अर्धधातुके परे गुणः. सो अत्र अग्रे तास् प्रत्ययः अस्ति, सः अर्धधातुक प्रत्ययः, तेन इटः गुणः भवति वा? Is it because of the guna definition? What is the definition of guna? At gunaha. So no, that is only for a sandhi. Here we are talking about sarvadhatuka ardhadhatukayo. Just like the bhu gets guna because of sarvadhatuka ardhadhatukayo, can this e also get guna because of sarvadhatuka ardhadhatukayo? Because there is an ardhadhatuka pratyaya. कः सूत्रार्थः सार्वधातुक अर्धधातुकयोः इत्यस्य? इगन्तस्य अङ्गं किम्? अङ्गं किम् अत्र? अङ्गं नाम किम्? हलन्तम् अङ्गं भवति अत्र त इति। अत्र अङ्गद्वयम् अस्ति वस्तुतः। भू इति अङ्गं फार् तास्, फार् इतास् एक्चुअली। अत्र तास् इति प्रत्ययः, प्रत्ययस्य इडागमः, तदेव अस्माभिः पुनः पुनः उच्यते। आर्धधातुकस्य इड् वलादेः इति प्रत्ययस्य आगमः। तर्हि इतास् इति प्रत्ययः, तस्य अङ्गमस्ति भू इति धातुः। इतास् इति आर्धधातुकप्रत्ययः, अङ्गं भू इति इगन्तमस्ति, अतः तस्य सार्वधातुक आर्धधातुकयोः इत्यनेन गुणः भवति। ई इति तु अङ्गं नास्ति, ई इस् इन् द प्रत्यय, and therefore it will not get sarvadhatuka ardhadhatukayoh. You cannot apply sarvadhatuka ardhadhatukayoh because e is not at the end of an anga. Bhu ityeva angam, e iti angasya ante nasti. Atah sarvadhatuka ardhadhatukayoh ityasya praptihi nasti. So where is the prapti of guna? गुणः न भवति भगिनी। इकार भवति चेत् सः प्रश्नः किमर्थः? इदानीं क्षम्यताम्। गुणः भवति, गुणस्य प्राप्तिः अस्ति, तदर्थमेव प्रश्नः पृष्टः। गुणस्य प्राप्तिः अस्ति। Which is the other sutra which gives guna? पुगन्तलघुपदस्य च। अत्र भो ईत् इत्यपि अङ्गम्, आ इति प्रत्ययः, right? So bhavit, even if you make it as bhavit iti angam, a iti ting pratyayah, saha laghu padhah asti, ikarah upadhayam asti, sacha laghu asti, ataha puganta laghu padhasya cha ityanena ikarasya gunah bhavati va iti prashnah. Should you make it bhaveta iti prashnah? So praptihi tatha puganta laghu padhasya cha, because the anga for it is bhu, but the anga for the ting pratyaya is bho it tas. Bhavitas iti tatra as iti tilope krite
Idanim saha ikaraha upadhayam agataha. Right? So before that there was no prapti. If you have bhu I tas fully, you don't have the prapti for guna. Kimartham ikaraha upadhayam nasti. Yada tas ityatra tilopaha kritaha इदानीं तु लघु इगुपधः अस्ति अतः पुगन्तलघुपधस्य च इत्यनेन तस्य गुणः भवति वा इति प्रश्नः न भवति इति उत्तरं कारणमस्ति दीधीवेवीटाम् इति सूत्रम्. So it is immediately after Niti cha 116, Niti cha is 115, Didhi Vevitam iti 116. So if you see here, after Niti cha, so na dhatu lopa ardha dhatuke ityataha na iti anuvartate, gunaha vridhihi iti anuvartate. So Didhi Vevi itam, it idagamasya yaha ikaraha, tasya kutrapi gunaha na bhavati. So Didhi Vevi iti dhatu dvayam. They are specific dhatus. Tesham gunaha na bhavati iti. Idagamena yaha ikaraha praptaha. Tasya kadapi gunaha na bhavati iti sutrena nishedhaha asti. Ataha gunaha na bhavati. So Didhi Vevi tam iti sutrena gunaha na bhavati iti uttaram. Ankadvayasya prashnah chet kevalam etavad likhyate ched alam. पञ्चानाम् अङ्कानां प्रश्नः एवमेव पृच्छ्यते चेत् तत्र प्राप्तिः प्रदर्शनीया. सर्वत्र प्राप्तिपूर्वकः निषेधः. प्राप्तिः कथं? So to understand that, you have to understand what is anga, where is the idagama coming, and which is the anga for what. Katham prapti. Astu spashtam? आं भगिनी, धन्यवादः. तर्हि इकार तास् प्रत्ययोः मेलनमेव स्वीक्रियते किल? आमाम्, इकारः सर्वदा तास् प्रत्ययस्य अङ्गमेव. इतास् इति प्रत्ययः. किन्तु प्रत्ययस्य गुणः न भवेत् इति नास्ति. इट् इस् आल्सो एन् अङ्ग. यस्मात् प्रत्ययविधिः तदादि इत्यनेन पूर्णम् अङ्गं भवति. अङ्गस्य अवयवः सः इकारः. अस्तु, धन्यवादः. अस्तु भगिनी, यस्, मम प्रश्नः भूषणसारस्य अवकाशः अस्ति भगिनी? प्रश्नः दृष्टः मया एव वस्तुतः पठनीयं भगिनी. गत्वा तत्र किम् उक्तं तदपि अस्ति, अन्यत् अपि अस्ति भगिनी. पृच्छामि वा इदानीं? भूषणसारस्य चेत् अहं दृष्ट्वा एव उत्तरं ददामि. अत्र प्रक्रियायां चेत् तद् नास्ति, अन्यत्. मम प्रश्नः तत्र यत् प्रेषितं तद् नास्ति, अपरः अपि अन्यत् आसीत्. अत्र पुनः फलं धात्वर्थः व्यापारः अवाच्यः इति चेत् इति अन्तिमे घट्टे अपि वदन्ति खलु, चैत्रः गमनवान् इति ग्रामो गमनवान् इति प्रयोगापत्तिः फलानुक्तिदशायां. तद् टु रीइन्फोर्स्मेंट वदन्ति वा? ऑल दोस् 3 एग्जाम्पल्स्, व्यापारस्य विगमे फलसत्त्वे तथापि पाको विद्यते इति प्रयोगः स्यात् इति. जस्ट दे बिगिन. सामान्यतः भूषणसारे तदेव भिन्न भिन्न पक्षाः भवन्ति. सी द थिंग इज, फॉर टू अंडरस्टैंड भूषणसार it is expected to know the reasoning of different shastras. Nayayikaah kim kim vadanti. See, the Bhushanasara is a 17th century text. This dialogue about what is Dhatvartha has been happening since at least 8th century. मीमांसकाः किमपि वदन्ति, तस्य उत्तररूपेण वैयाकरणाः किमपि वदन्ति, तस्य उत्तररूपेण पुनः नैयायिकाः वदन्ति. So Bhushanasara is a collection of all those dialogues. So what he does is, he doesn't directly tell whom he is targeting, but usually in the Bhushanasara he will be targeting some samadhana given by some Nayayika or Mimamsaka somewhere. So tat kim iti jnatum vastutah vyakhyanaani ashritya pathaniyam bhavati. So specifically I will look it up and let you know, because it's like almost 3 or 4 years since my only problem, I have understood, ultimately when I recollect an example, I cannot understand why that example is quoted there. Is it the only intention where they explain, or why? Because circling around, I'll come to the same point.
What are they trying to There convey? will be subtle differences. Yeah. There are cases where different examples may seem to be saying the same thing, but generally there is at a deeper level there will be a difference. For now, for the first time, it's okay if you can take it as okay, multiple examples for reinforcing the same point. That will work. But actually there are subtle differences for each of the examples he gives. Yeah, because Shastra, they're very particular in quoting the Yeah. examples, right? Definitely, especially in such arguments, it is always extremely specifically targeted. But yes, I understand at a first level, it will appear as if we are doing the same argument again and again. I wrote notes thrice, but today suddenly the question came when phala is not at all vachya. How can they tell gatham karoti, that gatham prasakti, how will they define? Their definition of this one is only different. They need not But still define they karma agree as with Gata. phalashraya. Okay. Only if you take karma as phalashraya karma, you have that problem. Karma can be defined in a different way also. Okay. Okay, Bhagini, I'll thank look you. it up and I'll explain, Bhagini. Okay, yeah, thank you very much. Yeah. येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।